नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं वैदिक सूक्तस्य द्वितीय भागस्य वरुण सूक्तस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। वरुण सूक्तस्य ऋषयः के भवन्ति? शून शेप वसिष्ठाः। वरुणस्य निवासस्थानं कुत्र भवति? द्युस्थाने। वरुणः कस्य स्थानस्य देवता भवति? द्युस्थानस्य। वरुण सूक्ते कति सूक्तानि अथवा मंत्राः सन्ति? 12। वरुणदेवः कौ लोकौ धरति? द्यौ पृथिवीलोकौ। स्वर्लोक आदित्यलोक नक्षत्रलोकानां प्रेरकदेवः कः? वरुणः। ऋग्वेदानुसारेण शासकः कः देवः भवति? वरुणः। वरुणस्य ऋग्वेदानुयायी मुख्यरूपं किं भवति? शासकः अथवा शासनम्। जनानां पापपुण्ययोः सत्यासत्ययोः रक्षणावेक्षणं कः देवः करोति? वरुणः। ऋग्वेदानुसारं वरुणस्य रूपं कीदृशं भवति? उज्ज्वलम्। वरुणस्य नेत्रं किं भवति? सूर्यः। सूर्यः कस्य नेत्रं भवति? ऋग्वेदानुसारेण वरुणस्य। वरुणः कीदृशं वस्त्रं धरति? सुवर्णवस्त्रम्। वरुणः कस्मिन् आसने उपविशति? कुशासने। वरुणस्य रथः कस्य समानः दीप्तिमान् भवति? सूर्य समानः। वरुणस्य रथं ये आक्रोशन्ति ते के भवन्ति? अश्वाः। वरुणस्य गुप्तचराः कुत्र व्याप्ताः सन्ति समग्र विश्वे? रात्रिदिवसयोः अधिष्ठाता देवः कः? वरुणः। वरुणः कयोः अधिष्ठाता देवः भवति? रात्रिदिवसयोः। संसारं नियमेन चालयितुं कः देवः व्रतं दधार अथवा अधरत्? वरुणदेवः। ऋग्वेदे वरुणस्य कानि कानि विशेषणानि दत्तानि सन्ति? क्षत्रियः स्वराट् उरुशंसा मायावी घृतव्रतः दिवः कविः सत्योजा विश्वदर्शनः
वरुणस्य वर्णाः कीदृशाः रक्तवर्णाः वरुणसूक्तं कस्मिन् वेदे वर्तते ऋग्वेदे अद्य एतावत् पर्यन्तं वरुणसूक्तस्य विषये वयम् आलोचनां कृतवन्तः। श्वः उषासूक्तस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।